वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यो नमः। शुद्धिकौमुदी वर्गे इदमस्ति सप्तमं सत्रम्। पूर्वतनसत्रविषये आगतः कश्चन प्रश्नः अस्ति। प्रथमं तस्य समाधानम् उक्त्वा अनन्तरम् अन्यं विषयं निरूपयामि। हैदराबादतः वंशी सुधा नाम्नी काचित् भगिनी प्रश्नं कृतवती अस्ति। गुरुशब्दः उभयलिङ्गः अस्ति वा? कथं तस्य प्रयोगः करणीयः इति। प्रश्नः उचितः एव। अस्माकं गुरवः पुरुषाः अपि भवन्ति, महिलाः स्त्रियः अपि भवन्ति। अतः कथं प्रयोगः करणीयः इति प्रश्नः भवितुम् अर्हति। साधुः प्रश्नः अस्ति। उत्तरम् इदमस्ति। विद्यादाता इत्यर्थकः यः गुरुशब्दः अस्ति स च शब्दः पुल्लिङ्गे एव। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः इत्यस्ति खलु। येन चक्षुषोः उन्मीलनं क्रियते तादृशं गुरुं यः शब्दः वदति स च शब्दः पुल्लिङ्गः एव। तद्वाचकः शब्दः पुल्लिङ्गः एव। कथं प्रयोगः करणीयः? अहं वदामि, सोति नागराजः मम गुरुः। आदरणीय पुष्पादीक्षितवर्या मम गुरुः। नागराजः अपि गुरुः, पुष्पादीक्षितमहोदया अपि गुरुः इत्येव। यतः स च शब्दः पुल्लिङ्गः एव, तथैव प्रयोगः करणीयः। किन्तु गुरुशब्दः विशेष्यनिघ्नः अपि अस्ति। त्रिषु लिङ्गेषु तस्य प्रयोगोऽपि अस्ति। पुल्लिङ्गे गुरुः इति, स्त्रीलिङ्गे गुर्वी इति, नपुंसकलिङ्गे गुरु इति च प्रयोगः अस्ति। किन्तु तत्र अर्थः भिन्नः। बृहत् इत्यर्थे, महत् इत्यर्थे तस्य शब्दस्य प्रयोगः क्रियते। सामान्यप्रयोगे वक्तुं शक्नुमः, मम महान् क्लेशः अस्ति इत्यर्थे गुरुः क्लेशः अस्ति। महत् कष्टम् अस्ति इत्यर्थे गुरु कष्टम् अस्ति। महती वेदना अस्ति इत्यर्थे गुर्वी वेदना अस्ति। एवं प्रयोगः कर्तुं शक्यते। प्राचीनैरपि एतादृशाः प्रयोगाः कृताः एव। विशिष्य कालिदासस्य एव प्रयोगः अस्ति रघुवंशे द्वितीयसर्गे। सन्तानार्थाय विधये स्वभुजादवतारिता तेन धूर्जगतो गुर्वी सचिवेषु निचिक्षिपे। दिलीप महाराजः सन्तानार्थाय विधिं कर्तुम् इष्टवान्। तदर्थं वसिष्ठाश्रमं प्रति गन्तुम् उद्युक्तः अभवत्। एतावत्पर्यन्तम् ऊढः राज्यभारः किं कर्तव्यः? तदर्थं सः तं महान्तं भारं सचिवेषु निक्षिप्तवान्। कालिदासः लिखति, तेन जगतः गुर्वी धूः सचिवेषु निचिक्षिपे। धूः इति शब्दः स्त्रीलिङ्गशब्दः। अतः गुर्वी धूः सचिवेषु निचिक्षिपे। एवं स्त्रीलिङ्गे प्रयोगः दृश्यते। प्रसिद्धानि
अन्यानि अपि उदाहरणानि सन्ति एव। विद्वानेव विजानाति विद्वज्जन परिश्रमं न हि वन्ध्या विजानाति गुर्वी प्रसव वेदना। प्रसव वेदना इति विशेष्यमस्ति, तस्मात् कारणात् गुर्वी प्रसव वेदना। एवं गुरुशब्दः विशेष्यनिघ्नः अपि अस्ति, किन्तु अर्थः भिन्नः। शिशुशब्दः कथम् इति तस्याः प्रश्नः अस्ति। शिशुशब्दोऽपि एवमेव, किन्तु शिशुशब्दस्य अर्थद्वयमिति नास्ति। लघु अपत्यवाचकः शिशुशब्दः, सः शब्दः पुल्लिङ्गः एव। अतः बालः अस्ति, रमेशः एषः मम शिशुः। बालिका अस्ति इति चिन्त्यताम्, एषा रमा मम शिशुः। सर्वत्रापि शिशुः इत्येव प्रयोगः, यतः शब्दः पुल्लिङ्गः शब्दः अस्ति। एवं समाधानम् उक्त्वा अनन्तरम् अद्यतन पाठस्य आरम्भं करिष्यामि। तत्र शुद्धिकौमुदी पुस्तके 26तमं पृष्ठं, तत्र समानः शब्दः वृक्षवाचकोऽपि भवति फलवाचकोऽपि भवति, तस्य प्रयोगः कथमिति दर्शितम् अभवत्। अनन्तरमस्ति शेषः, उक्तात् अन्यः शेषः। लिङ्गविषये पूर्वं ये अंशाः उक्ताः तेभ्यः अन्येषामपि केषाञ्चन शब्दानां विषये अस्माभिः अवधातव्यं भवति। ते केचन यथा बालेन क्षन्तव्यं, जलेन सिक्तेभ्यः बीजेभ्यः अंकुराणि उत्पद्यन्ते इति वाक्यम् अस्ति। अत्र अंकुराणि इति दोषाय, अंकुराः इति पुंसि पुल्लिङ्गे एव प्रयोक्तव्यम्। तथा हि कोशः अंकुरोऽभिनवोद्भिदी इति अमरकोशः। अतः सस्येषु अंकुराः जाताः, प्रथमम् अंकुरः उत्पद्यते। एवं वयं प्रयोगं कर्तुं शक्नुमः। पुल्लिङ्गशब्दस्य प्रयोगः करणीयः। अनन्तरमस्ति यथा बीजः तथा खलु भवति अंकुरः। अत्रापि दोषः अस्ति। बीजशब्दः नपुंसके, हेतुर्न कारणं बीजम् इति अमरः। तत्र बीजम् इति स्पष्टतया नपुंसकलिङ्गस्य निर्देशः कृतः अस्ति। अतः बीजम् इति नपुंसके प्रयोक्तव्यं, न तु पुंसि। तर्हि यथा बीजस्तथाङ्कुरः इति कश्चन प्रयोगः अपि श्रूयते। कदाचित् सः प्रामादिकः एव स्यात् इति चिन्तनीयं शुद्धिकौमुदीकारस्य दृशा। अग्रे अस्ति एतत् नगरं धनिनाम् आकरम् अस्ति। प्रथमं लिखितं वाक्यम् एवमस्ति। परिष्कारः सूचितः अस्ति। आकरः अस्ति इति पुंसि प्रयोक्तव्यं, पुल्लिङ्गे प्रयोगः करणीयः। किमर्थमिति चेत् आकरशब्दः पुंसि। तथा हि अमरः खनिः स्त्रियाम् आकरः स्यात्। आकरः इति स्पष्टतया पुल्लिङ्गनिर्देशः कृतः अस्ति। तो खनिशब्दस्य प्रयोगः क्रियते चेत् स्त्रीलिङ्गः सः। अतः एतत् नगरं पंडितानां खनिः इत्यपि वक्तुं शक्यते, किन्तु एतत् नगरं पंडितानाम् आकरः इत्यपि वक्तुं शक्यते। अनन्तरशब्दः अस्ति
अयं पंडितः ज्ञानानाम् आगारः अस्ति। अत्रापि आगारम् इति नपुंसके प्रयोगः साधुः। आगार शब्दः नपुंसके। अमरकोशो यथा भवनागारमन्दिरम्। भवनम् आगारं मन्दिरम् इति सर्वे नपुंसकलिङ्गाः शब्दाः सन्ति। अतः आगारम् इति नपुंसके एव प्रयोगः उचितः। कारागारः एव श्रीकृष्णस्य जन्मस्थानम् आसीत्। कारागारम् इति प्रयोक्तव्यम्। आगार शब्दः नपुंसके इति पूर्वम् उक्तमेव। एतत् सम्बन्धिनः अन्येपि प्रयोगाः दृश्यन्ते। यथा पाठ्यपुस्तकविषये श्वः कार्यागारः भविष्यति। बहवः शिक्षकाः एतस्य शब्दस्य प्रयोगस्य अवसरं प्राप्नुवन्ति। अस्माकं विद्यालये परश्वः कार्यागारः भविष्यति इत्यादि वयं वदेम। किन्तु सर्वत्रापि कार्यागारम् इति प्रयोक्तव्यं। वर्कशाप् इत्यर्थे वयं कार्यागार शब्दस्य प्रयोगं कुर्मः। तस्मिन् अवसरे अस्माभिः कार्यागारम् इति प्रयोक्तव्यम्। कार्यस्य आगारं कार्यागारम्। समासे उत्तरपदम् आगारं नपुंसके न तु पुंसि। किन्तु बहूनां मुखतः कार्यागारः, यन्त्रागारः इत्यादि प्रयोगाः श्रूयन्ते। प्रायः ते सर्वे प्रामादिकाः इत्येव निर्णयः करणीयः भविष्यति। अग्रिमः प्रयोगः अस्ति अत्रत्यः पुस्तकभण्डारः अत्युत्तमः अस्ति। भण्डारः इति अपशब्दः। शुद्धिकौमुदीकारः लिखति भण्डारः इति अपशब्दः। पुस्तकभाण्डारम् इति पुस्तकभाण्डागारम् इति वा प्रयोक्तव्यम्। भण्डारः न भा तत्र दीर्घः। तथैव नपुंसके भाण्डागारम् अथवा भाण्डारम् इति रूपद्वयमपि प्रयोक्तुं शक्नुमः। भण्डार शब्दः संस्कृते नास्ति, कस्मिन्नपि कोशे नास्ति। अपेक्षितस्य अर्थस्य वाचकः भाण्डार शब्दः अस्ति। सः नपुंसके। तस्मिन्नेव अर्थे भाण्डागारम् इत्यपि शब्दः अस्ति, सोऽपि नपुंसके एव। सुभाषितविषये अस्माकं यत्र कुत्रापि संशयः भवति चेत् कस्यचित् पुस्तकस्य परिशीलनम् अस्माभिः क्रियते। स च ग्रन्थः अस्ति सुभाषितरत्नभाण्डागारम्। नपुंसके एव प्रयोगः अस्ति। अतः आगार शब्दः नपुंसके अस्माभिः स्मर्तव्यम्। अग्रिमं वाक्यमस्ति संस्कृतस्य महिमा केन वा वर्णयितुं शक्या। महिमा शब्दः नकारान्तः पुल्लिङ्गश्च न तु स्त्रीलिङ्गः। वाक्ये संस्कृतस्य महिमा केन वर्णयितुं शक्या इति स्त्रीलिङ्गशब्दस्य प्रयोगः कृतः अस्ति। किमर्थम् एवं क्रियते इति चेत् महिमा इति श्रवणेन आकारान्तभ्रान्तिः भवति अस्माकं। यथा ललिता, कलिका, मल्लिका इत्यादयः शब्दाः सन्ति। तद्वदेव महिमा इति शब्दः अपि स्यात् इति अस्माकं भ्रान्तिः भवति। अतः एव महिमा शब्दं स्त्रीलिङ्गं मत्वा वयम् अग्रे शक्या इत्यादि स्त्रीत्वेन प्रयोगं कुर्मः, किन्तु स च दोषाय। अतः संस्कृतस्य महिमा
केनापि वर्णयितुं न शक्यः इति प्रयोगः करणीयः। आकारान्तभ्रान्त्या केचन तस्य स्त्रीत्वं चिन्तयन्ति, किन्तु तथा नास्ति। नगरस्य अन्तिमे सीम्नि कश्चन सन्यासी वसति स्म इति वाक्यमस्ति। अन्तिमे सीम्नि इति प्रयोगः दोषाय। कुत्र दोषः इति चेत् अन्तिमायां सीम्नि इति प्रयोक्तव्यम्। किमर्थम् इति चेत् सीमन् शब्दः नपुंसकः। सीम, सीमनि, सीमानि इति रूपाणि भवन्ति। स च स्त्रियामस्ति। सीमा, सीमानौ, सीमानः स्त्रियामस्ति सः। एवमेव सीमा इति आकारान्तस्त्रीलिङ्गशब्दोऽपि अस्ति। सीमा इति आकारान्तस्त्रीलिङ्गशब्दोऽपि अस्ति, किन्तु सोऽपि शब्दः स्त्रियामेव। तथा हि कोशः सीम सीमे स्त्रियाम् उभे इति अमरः। अतः नकारान्तः पुंसि आकारान्तः स्त्रियामिति भ्रमः मास्तु। नकारान्तः वा भवतु आकारान्तः वा भवतु सीमशब्दः स्त्रीलिङ्गः एव। अतः नगरस्य अन्तिमायां सीम्नि अथवा नगरस्य अन्तिमायां सीमायां कश्चन सन्यासी निवसति, तथैव प्रयोगः अस्माभिः करणीयः। अग्रिमः शब्दः अस्ति, वाक्यम् अस्ति, बालिका हस्तात् पतितं दर्पणं भग्नम्। पतितः दर्पणः भग्नः इति पुंसि प्रयोक्तव्यम्। यतः दर्पणशब्दः पुंसि। अमरमाला वदति दर्पणः मुकुरः प्रोक्तः इति। प्रसिद्धम् एकम् उदाहरणं स्मर्तुं शक्नुमः। यस्य नास्ति स्वयं प्रज्ञा शास्त्रं तस्य करोति किं, लोचनाभ्यां विहीनस्य दर्पणः किं करिष्यति इति हितोपदेशकारादीनां प्रयोगाः अपि अत्र उपोद्बलकाः सन्ति। नाम एतस्यैव वादस्य पोषकाः सन्ति। अतः दर्पणः इति पुल्लिङ्गशब्दः तथैव प्रयोगः करणीयः। किन्तु शुद्धिकौमुदीकारः अन्यदपि उदाहरणं दर्शयति। धर्मसेनस्य कश्चन प्रयोगः दृश्यते। किं तद्दर्पणमस्ति यत्र सकलम्। अत्र अस्ति किं तत् दर्पणम् अस्ति। नपुंसकलिङ्गे प्रयोगः कृतः अस्ति इति सः दर्शयति। अत्र दर्पणस्य नपुंसकता प्रयुक्ता इति तु स्फुटम्, किन्तु अयं क्वाचित्कः प्रयोगः। क्वचिदेव भवः क्वाचित्कः। कुत्रचितेव प्रयोगः कृतः अस्ति, क्वाचित्कः प्रयोगः। अतः प्रमाणभूतं भवितुं नार्हति। यदि तथैव प्रयोगः अन्यत्र महाकवीनां काव्येषु दृश्यते तर्हि अस्माभिः स्वीकर्तुं शक्यते, किन्तु क्वचिदेव एतादृशः प्रयोगः अस्ति इति कारणतः अङ्गीकर्तुं न शक्यते। तस्मात् दर्पणशब्दस्य पुंसि प्रयोगः एव शिष्टसम्मतः। ग्रन्थकारस्य धारणा एषा अस्ति। अग्रिमं वाक्यमस्ति, बुद्धिर्यस्य बलं तस्य इति आभाणकम् एकं श्रूयते। सर्वेपि वयम् अस्माकं भाषणसमये वदामः एव, अस्माकं मातृभाषायां किञ्चन आभाणकम् अस्ति इति वयं वदामः एव।
किन्तु अत्र आभाणकशब्दः पुंसि प्रयोक्तव्यः। अतः आभाणकः एकः श्रूयते इति प्रयोक्तव्यम्। येषु कोशेषु आभाणकशब्दः दर्शितः अस्ति तेषु सर्वत्र तस्य पुंस्त्वमेव दर्शितमस्ति, न तु नपुंसकत्वम्। अतः एकः आभाणकः अस्ति, भवतापि एकः आभाणकः उच्यताम्। एवमेव अस्माभिः प्रयोगः करणीयः। मया एवम् एकः आभाणकः स्मर्यते, आभाणकः श्रुतः, एवं पुल्लिङ्गप्रयोगः अस्माभिः करणीयः। अनन्तरमस्ति प्रथमस्थानं प्राप्तवते बहुमानं प्रदत्तम्। भिन्नभिन्नस्पर्धाः प्रतियोगिताः वा भवन्ति, तत्र यः प्रथमं स्थानं प्राप्नोति तस्मै बहुमानं प्रदत्तम् इति वाक्यस्य प्रयोगः। किन्तु बहुमानः प्रदत्तः इति वक्तव्यम्। बहुमानशब्दः पुंसि, सम्मानः, अधिकगौरवम् इत्यादयः अर्थाः यथा, तथैव पारितोषिकम् इत्यपि अर्थः अस्ति तस्य। अतः कस्मैचित् बालकाय किञ्चित् दत्तं चेत् मया बहुमानः दीयते इति प्रयोगः न करणीयः इति नास्ति, किन्तु बहुमानं दीयते इति न वक्तव्यम्। पारितोषिकम् इत्यर्थेपि कदाचित् बहुमानशब्दस्य प्रयोगः क्रियतां नाम, किन्तु पुल्लिङ्गप्रयोगः करणीयः। बहुमानः दीयते, बहुमानः दत्तः इत्येव प्रयोगः करणीयः भविष्यति। अग्रिमं वाक्यमस्ति, धेनुः किसलयान् खादति। किसलयान् इति दोषाय, किसलयानि इति नपुंसके प्रयोक्तव्यम्। किसलयः इति पुल्लिङ्गशब्दः दोषाय, किसलयशब्दः नपुंसके। तथा हि अमरः पल्लवोस्त्री किसलयम्। पल्लवशब्दः चेत् अस्त्री नाम पुल्लिङ्गे वा नपुंसकलिङ्गे वा प्रयोक्तुं शक्यते, पल्लवः इति वा पल्लवम् इति वा। किन्तु किसलयशब्दस्तु किसलयम् इति नपुंसके एव। अतः धेनुः किसलयानि खादति इति प्रयोगः करणीयः। अहं सस्ये किसलयानि पश्यामि, एवं प्रयोगः करणीयः। अग्रे च कालिदासः कविरत्नः अस्ति इति वाक्यम्। कविरत्नम् इति प्रयोक्तव्यम्। कविः रत्नम् इव इति उपमितसमासः। अग्रे यः शब्दः भवति उपमारूपेण दातुं योग्यः शब्दः, तेन सह समासः भवति। जातौ जातौ यदुत्कृष्टं तद्रत्नम् अभिधीयते इति हि प्राचीनोक्तिः। इत्युक्ते कालिदासः सर्वेषु कविषु श्रेष्ठः इति वक्तुम् इच्छति, यः वदति सः। अतः सः कविरत्नम् इति वाक्यं वदति। जातौ जातौ यत् उत्कृष्टं तत् रत्नम् अभिधीयते इति प्राचीनोक्तिः। रत्नं स्वजातिश्रेष्ठे स्यात् मणौ इति हैमकोशः, तस्मिन् कोशेपि एवं दर्शितमस्ति। अतः रत्नशब्दः नपुंसके एव। उपमितसमासे एषः कर्मधारयसमासः, उपमितं व्याघ्रादिभिः इति किमपि उदाहरणमस्ति। उपमितसमासे कर्मधारये उत्तरपदस्य प्राधान्यम्। तस्मात् रत्नशब्दस्य यत् लिङ्गं
तदेव भवति समस्तपदस्यापि। रत्नशब्दः नपुंसके इत्यतः कविरत्नशब्दः अपि नपुंसके एव। रत्नशब्दः नपुंसके इत्यतः कविरत्नशब्दः अपि नपुंसके एव। कालिदासः कविरत्नम्। तस्य रत्नशब्दस्य नियतलिङ्गत्वात् कालिदासपदस्य विशेषणं सत् अपि तत् नपुंसके एव। एतद्विषये प्रयोगप्रसङ्गाः बहवः भवन्ति। काचित् विदुषी अस्ति, तया विद्यारत्नम् इति गौरवं किञ्चित् प्राप्तं भवति। अतः तस्याः नाम उक्त्वा एषा भगिनी विद्यारत्नम् अस्ति इत्येव वक्तव्यं। भगिनी इति कृत्वा विद्यारत्ना इति न वक्तव्यम्। अन्यानि प्रसिद्धानि उदाहरणानि सन्ति एव। भारतरत्नम् अब्दुल् कलामः। अब्दुल् कलामः भारतरत्नम् अस्ति। अतः रत्नशब्दः नपुंसके एव। अग्रिमं वाक्यमस्ति अहोरात्रं दिनम् इति उच्यते। अत्रापि अहोरात्रः इति प्रयोक्तव्यम्। अहोरात्र शब्दः पुंसि पुल्लिङ्गे, अहश्च रात्रिश्च अनयोः समाहारः अहोरात्रः। रात्रान् हाहाः पुंसि इति विशेषविधानमस्ति। इति सूत्रेण अहोरात्र शब्दस्य पुंस्त्वम् अस्ति। अतः अहोरात्रः इत्येव प्रयोगः करणीयः। तर्हि कदाचित् सः परीक्षार्थम् अहोरात्रं पठति इति वाक्यप्रयोगः श्रुतः खलु इति यदि उच्यते, अहोरात्रं पठति इत्यादौ तु तस्य अहोरात्र शब्दस्य क्रियाविशेषणता, तन्नाम कर्मत्वम् आगतम्। कर्मणः द्वितीया लोके सिद्धा एव, किन्तु तत् नपुंसकता भ्रमं जनयति कदाचित्। अतः अहोरात्रं पठति इति वाक्यप्रयोगः मया श्रुतः अस्ति। अहोरात्रम् इत्यस्ति, अतः नपुंसकलिङ्गं खलु इति भ्रमः न करणीयः। तत्रापि पुल्लिङ्गः शब्दः एव, किन्तु क्रियाविशेषणत्वात् तस्य कर्मत्वम्, अतः द्वितीयाविभक्तिप्रयोगः कृतः अस्ति इति समाधानम्। अनन्तरं सन्तानं नास्ति इत्यतः तेन महान् खेदः प्राप्तः। सन्तानः इति पुंसि प्रयोक्तव्यम्। सन्तान शब्दः पुंसि। तथा हि कोशः वंशोऽन्ववायः सन्तानः इति अमरकोशः। वंशः, अन्ववायः, सन्तानः, एते सर्वेपि शब्दाः पुल्लिङ्गाः। अग्रिमं वाक्यमस्ति कार्यक्रमस्य आयोजकैः चतुष्पथः सम्यक् अलङ्कृतः। चतुष्पथः अलङ्कृतः इति प्रयोगः दोषाय। चतुष्पथम् अलङ्कृतम् इति प्रयोक्तव्यम्। तदा केचन दक्षिणापथः भोज 50 पञ्चवर्षाणि सप्तमासादिनत्रयं भोजराजेन भोक्तव्यः सगौडो दक्षिणापथः। एवं प्रयोगः अस्ति खलु इति प्रश्नः भवितुमर्हति। किन्तु उत्तरमस्ति यद्यपि पथिन् शब्दः प्रथमायां पन्थाः इति रूपं, पन्थाः, पन्थानौ, पन्थानः इति रूपाणि भवन्ति। सा यद्यपि पुल्लिङ्गे तथापि चतुष्पथ शब्दः तु नपुंसके।
दक्षिणापथशब्दस्तु पुल्लिङ्गे। किमर्थमिति चेत् पथः संख्याव्ययादेः इति किञ्चन वार्तिकम् अस्ति। तेन वार्तिकेन संख्यादेः परस्य कृतसमासान्तस्य पथशब्दस्य नपुंसकता विहिता। पूर्वपदं यदि संख्या अस्ति तर्हि तस्य शब्दस्य नपुंसकत्वं। तस्मात् कारणात् चतुष्पथं, पूर्वं चतुर् इति शब्दः अस्ति, संख्यावाचकः शब्दः अस्ति। तस्मात् कारणात् चतुष्शतं क्षन्तव्यं, चतुष्पथम् इति नपुंसकलिङ्गे प्रयोगः करणीयः। अग्रिमं वाक्यमस्ति तपसि निरतस्य मुनेः पुरतः अप्सराः गोचरा जाता। अत्रापि दोषः अस्ति। गोचर शब्दः पुंसि, गोचर संचर इत्यादि सूत्रेण गोचर शब्दः घान्तः निपातितः। गोचर शब्दः घप् प्रत्ययान्तः इति निपातनं कृतमस्ति। घान्ताः शब्दाः सर्वे पुल्लिङ्गाः भवन्ति। घान्तः पुंसि एव। अतः अप्सराः मुनेः दृष्टेः गोचरः इति वक्तव्यम्। अप्सराः इति स्त्रीलिङ्गशब्दः, तो अप्सराः मुनेः दृष्टेः गोचरः अभवत् इति वक्तव्यम्। अथवा सरलः अन्यः मार्गः अस्ति, अप्सराः दृष्टेः गोचरतां गता, गोचरतां गता, एवं वा प्रयोगः करणीयः इति ग्रन्थकारः दर्शयति। किन्तु कुत्रचित् स्त्रीलिङ्गशब्देपि प्रयोगः दृष्टः। भोजराजः चम्पूरामायणे बालकाण्डे लिखति, मन्दमन्दमपयद्वलित्रया गाधता विषयनाभिगह्वर कोसलेन्द्रदुहितुः मध्ययष्टिरपि दृष्टिगोचरा। मध्ययष्टिः दृष्टिगोचरा अभूत् इति स्त्रीलिङ्गे प्रयोगः कृतः अस्ति। अतः किं कर्तव्यं? ममापि प्रश्नः आगतः एव। किन्तु शुद्धिकौमुदीकारस्य आशयः अस्ति प्रायः सोऽपि प्रयोगः प्रामादिकः स्यात् अथवा क्वाचित्कः प्रयोगः इति कृत्वा वयं तं प्रयोगं न अनुसरेम इति धारणा अस्माकम्। अग्रिममस्ति वाक्यं सुखहेतूनि भोगसाधनानि को वा न इच्छेत्। सुखहेतूनि भोगसाधनानि को वा न इच्छेत् इति वाक्यमस्ति। किन्तु अत्र दोषः अस्ति। सुखहेतून् इति पुल्लिङ्गशब्दस्य प्रयोगः करणीयः। किमर्थमिति चेत् हेतुशब्दः पुंसि, हेतुर्नाकारणं बीजम् इति अमरः। हेतुः इत्येव स्पष्टतया पुल्लिङ्गस्य निर्देशः कृतः अस्ति। सुखहेतुः इत्यत्र षष्ठी तत्पुरुषः, सुखस्य हेतुः सुखहेतुः। तत्पुरुषे उत्तरपदस्य यत् लिङ्गं तदेव लिङ्गं समस्तपदस्यापि। अतः सुखहेतुशब्दस्यापि पुंस्त्वमेव युक्तम्। बहुव्रीहि समासस्थो न, येन अत्र अन्यपदार्थप्राधान्यम् उच्येत। सुखहेतून् भोगसाधनानि इत्यत्र एवं वाक्यस्य प्रयोगे मम मनः न रमते इति कश्चित् वदति चेत्, सुखहेतून् भोगसाधनानि इत्यत्र यदि मनः न रमते तर्हि सुखहेतुभूतानि इति प्रयोगः क्रियताम्।
बुद्धिमान् अस्ति शुद्धिकौमुदीकारः, सः तदर्थं यदि मनः न रमते तर्हि तत्र भूतं प्रवेशयन्तु। सुखहेतुभूतानि भोगसाधनानि इति प्रयोगः क्रियते चेत् विशेषणविशेष्यभावस्यापि स्पष्टता भवति। सुखहेतुभूतानि भोगसाधनानि। अतः भूतस्य प्रवेशनेन अस्माकं भ्रमस्य निवारणमपि जायते, तद् कर्तुं शक्यम् इति सरलः उपायः अपि दर्शितः अस्ति। एवमेव यदि पापः क्रियते तर्हि भवता नरकं प्राप्यते। अत्रापि दोषः अस्ति, वस्तुतः दोषद्वयमस्ति। नरकम् इति प्रयोगः दोषाय, नरकं प्राप्यते न नरकः प्राप्यते। किमर्थमिति चेत् पापशब्दस्य पुंसि प्रयोगः अपि दोषाय, नरकः इति पुंसि प्रयोक्तव्यं, नरकः इति पुल्लिङ्गशब्दस्य प्रयोगः करणीयः। किमर्थमिति चेत् नरकशब्दः पुंसि एव। अमरकोशप्रामाण्यं यथा स्यान्नारकस्तु नरको निरयो इति। किन्तु पापशब्दः नपुंसके। कोशो यथा पापं किल्बिष कल्मषम् इति अमरकोशः। अतः पूर्वतनं वाक्यं यदि शुद्धं वक्तव्यं तर्हि कथं प्रयोगः करणीयः इति चेत् एवमेव यदि पापं क्रियते तर्हि भवता नरकः प्राप्यते। उभयत्रापि परिष्कारः करणीयः। एवमेव यदि पापं क्रियते तर्हि भवता नरकः प्राप्यते इति शुद्धः प्रयोगः। अग्रिमं वाक्यमस्ति हिमालये सर्वत्र हिमः एव परिदृश्यते। हिमः एव परिदृश्यते। हिमशब्दः नपुंसके। अतः हिमम् इति प्रयोक्तव्यं। तुषारः तुहिनं हिमम् इति हि अमरः। तुषारशब्दः पुल्लिङ्गः, किन्तु हिमशब्दः अस्ति सः नपुंसकलिङ्गः एव। अतः हिमालये सर्वत्र हिमं दृश्यते इति प्रयोगः करणीयः। यदि वयं किञ्चित् संस्कृतसाहित्यं पठितवन्तः भवेम, कांश्चित् प्रयोगान् यदि स्मरेम तर्हि लिङ्गज्ञाने अस्माकम् अत्यन्तं लाभः भवति। हिमशब्दस्य विषये मम संशयः जातः। झटिति अहं यदि स्मरामि कालिदासस्य प्रयोगम्, अनन्तरत्नप्रभवस्य यस्य हिमं न सौभाग्यविलोपि जातम्। तत्र हिमम् इति नपुंसके प्रयोगः कृतः अस्ति। अतः तस्य प्रयोगस्य स्मरणवशात् अयं शब्दः नपुंसकलिङ्गः इति स्पष्टतया अहम् अवगन्तुं शक्नोमि। अतः प्रयोगानुस्मरणं लिङ्गज्ञाने किञ्चन एकम् उत्तमं साधनम्। अग्रिमं वाक्यमस्ति मम कार्ये बहूनि विघ्नानि आगतानि। अत्रापि बहवः विघ्नाः आगताः इति प्रयोक्तव्यं। तन्नाम विघ्नशब्दस्य पुल्लिङ्गे प्रयोगः करणीयः। किमर्थमिति चेत् विघ्नशब्दः पुंसि। विघ्नोऽन्तरायः प्रत्यूहः इति अमरः। विघ्नः, अन्तरायः, प्रत्यूहः एते सर्वेपि शब्दाः पुल्लिङ्गाः एव। अतः तस्य नपुंसकता न भवति कथमपि। प्राचीनानां प्रयोगाः स्मर्यन्तां, वाक्यानि स्मर्यन्ताम् इति अहं वदामि। कश्चन झटिति स्मृत्वा मया वाक्यप्रयोगः श्रुतः अस्ति, श्रेयांसि बहुविघ्नानि इति प्रयोगः स्मर्यते। तत्र बहुविघ्नानि इति नपुंसके प्रयोगः अस्ति खलु इति कश्चन पृच्छेत्, किन्तु तत्र अन्यथा। बहवः विघ्नाः
अस्मिन्निति बहुविघ्नं बहुव्रीहि समाहान्तं पदं तत् बहुविघ्नं तस्य बहुवचनं रूपमस्ति बहुविघ्नानि श्रेयांसि सर्वदापि बहुविघ्नसहितानि भवन्ति बहुविघ्नानि इति तो विशेषणं श्रेयांसि इति तो विशेष्यम् अतः तद् स्मृतम् इति कारणतः अन्यथा ग्रहणं न कर्तव्यं विघ्नशब्दः पुल्लिङ्गे अस्ति अतः कार्ये बहवः विघ्नाः आगच्छन्ति इति अस्माभिः प्रयोगः करणीयः अनन्तरमस्ति पूर्णा कुक्षिः यस्य सः पूर्णकुक्षिः कुक्षि शब्दस्य उदरम् इत्यर्थः पूर्णः कुक्षिः इति प्रयोक्तव्यम् पिचण्डकुक्षी जठरोदरं तुन्दम् इति अमरः तत्र कुक्षि शब्दः पुल्लिङ्गः इति निर्देशः कृतः अस्ति अतः तथैव प्रयोगः करणीयः कुक्षिः पूर्णः अभवत् पूर्णः कुक्षिः तथैव प्रयोगः करणीयः अनन्तरं वाक्यमस्ति धनिकेन कंबलानि वितीर्णानि अत्रापि कंबलाः वितीर्णाः इति पुल्लिङ्गशब्दस्य प्रयोगः करणीयः किमर्थमिति चेत् कंबलशब्दः पुंसि तथा हि अमरः समौ रल्लककम्बलौ रल्लकः इति अपि कश्चन शब्दः अस्ति कंबलशब्दोऽपि अस्ति द्वौ अपि शब्दौ पुल्लिङ्गौ समौ रल्लककम्बलौ अग्रिमं वाक्यमस्ति अरण्ये कुटीराणि सन्ति अत्रापि कुटीराः इति प्रयोक्तव्यम् कुटीर शब्दः पुंसि ह्रस्वा कुटी रः प्रत्ययः कुटीरः एषः पुंसि रूढः विषयेऽस्मिन् कौमुद्याः तत्त्वबोधिनी व्याख्याने प्रामाण्यं यथा कुटी शमी शुण्डाभ्यां रः स्वार्थिकाः प्रकृतितः लिङ्गम् अतिवर्तन्ते इति पुल्लिङ्गता अत्र संगच्छते अस्य बहुविश्लेषणं न कुर्याम ममापि अधिकं ज्ञानं नास्ति किन्तु कुटीर शब्दः पुल्लिङ्गे तथा तु वयम् अनुसरणं करिष्यामः अग्रिमं वाक्यमस्ति वसंत ऋतुः उपस्थिता उपस्थितः इति प्रयोक्तव्यम् किमर्थमिति चेत् ऋतुशब्दः पुंसि न तु स्त्रियाम् इदानीं कः ऋतुः इति प्रश्नः करणीयो वा का ऋतुः इति प्रश्नः करणीयो वा इति बहूनां संशयः भवति किन्तु पुल्लिङ्गशब्दः एव अतः कः ऋतुः इत्येव प्रश्नः करणीयः अमरकोशे प्रयोगो यथा षडमी ऋतवः पुंसि ऋतुवाचकाः षडपि शब्दाः पुल्लिङ्गे एव अनन्तरं मेदिनी प्रामाण्यं यथा मेदिनी कोशस्य ऋतुर्वर्षादिषट्सु च इति आर्तवे मासि च पुमा अतः उभयत्रापि पुल्लिङ्गम् इत्येव सूचितमस्ति अस्माभिः तथैव प्रयोगः करणीयः अग्रिमं वाक्यमस्ति तस्य ललाटः विशालः अस्ति ललाटः विशालः अस्ति अत्रापि ललाटं विशालम् अस्ति इति प्रयोक्तव्यम् ललाट शब्दः नपुंसके संभाषण शिबिरे अस्माकं समस्या भवति एव
शरीरस्य अवयवानां परिचयं कारयामः एव वयं। कंठः, मुखं, कर्णः, नासिका, नेत्रं, तत्र कुत्रापि संशयः न भवति। किन्तु ललाटः वा ललाटं वा इति कश्चन संशयः अस्मादृशान् बाधते एव। किन्तु स्मर्तव्यं ललाटम् इति नपुंसकलिङ्गशब्दः। भाले गोध्यलिकालीकललाटानि इति हैमनाममालायां, हैमनाममाला इत्यपि कश्चन कोशः अस्ति, तत्र एवं प्रयोगः कृतः अस्ति। तस्मात् कारणात् ललाटम् इति स्मर्तव्यम्। तस्मिन् राज्ये सुभिक्षा वर्तते। सुभिक्षम् इति प्रयोक्तव्यम्। सुभिक्षं नाम धान्य समृद्धिः। तस्मिन् अर्थे नपुंसकता। प्रयोगो यथा सुभिक्षाणि विचित्राणि इत्यादि पंचतंत्रे प्रयोगः कृतः अस्ति। तथैव सुवृष्टिश्चेत् अभविष्यत् तदा सुभिक्षम् अभविष्यत् इति सिद्धान्तकौमुद्यां लृङ् लकारस्य उदाहरणत्वेन इदं वाक्यम् उदाहृतम् अस्ति। यदि सुवृष्टिः अभविष्यत् तर्हि सुभिक्षम् अभविष्यत्। एवं प्रयोगद्वयेपि सुभिक्षम् इति नपुंसकलिङ्गशब्दस्य प्रयोगः कृतः अस्ति। तर्हि सुभिक्षा इति न भवत्येव वा इति पृच्छन्ति चेत् तदपि रूपं भवति। कश्चन भिक्षुकः भिक्षार्थं गच्छति, तस्मिन् दिने शोभना भिक्षा लब्धा अस्ति, सः वदति मया सुभिक्षा प्राप्ता अस्ति। पाण्डवाः द्रौपदीं प्राप्य आगच्छन्ति, प्रायः मातरं ते वदन्ति इति मन्ये सुभिक्षा प्राप्ता अस्ति, शोभना भिक्षा प्राप्ता अस्ति, सुभिक्षा। सः प्रयोगः अपि भवितुमर्हति, किन्तु धान्य समृद्धि इत्यर्थे तु सुभिक्षम् इति नपुंसकलिङ्गस्य एव प्रयोगः करणीयः। एवं पृथक् पृथक् पदानां विषये तेषां लिङ्गविषये किञ्चिदिव चिन्तनं कृतमस्ति। अग्रे उत्तरपदविषये चिन्तनं करणीयमस्ति। अग्रिमायां कक्ष्यायां करिष्यामः। नमो नमः।